विष्णवे स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे नमो विष्णवे प्रभ विष्णुवाच सुता धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरश्शान्तनवं पुनरेवाभ्यभाषितः युधिष्ठिर उवाच किमेकं दैवतं लोके किं वापेकं परायणं शिवन्तकं कमर्चन्त प्राप्नुयो वा न वा शुभम् धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुजन्म संसार बन्धना श्रीभीष्मवाच जगत्प्रमं सुवन्नाम सहस्रेण पुरुषा सततो स्थितः श्रीमदात्रयं नित्यं भक्त्या पुरुषमव्ययं ध्यायन् सुवर्णमस्यं च यजमानस्तमेव अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवन्नित्यं सर्वदुःखातिको भवेत् मन्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतो मतः यद्यक्षा पुण्डरीकाक्षं सवैरश्चन्नरः सदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परा